हरे कृष्ण श्री श्रीगीताष्टोत्तरशतनामावली ॐ श्रीगीतादेव्यै नमः ॐ विमलाय नमः ॐ सुकदाय नमः ॐ मुनिसंस्तुताय नमः ॐ तत्त्वार्धबोधिन्यै नमः ॐ सर्वलोकसम्पूज्याय नमः ॐ श्रीकृष्णमुखनिस्पृताय नमः ॐ पापाग्ने नमः ॐ पुण्यदायै नमः ॐ महादेव्यै नमः ॐ निष्पृत्युहचितात्मिकायै नमः शोकमोहपहन्त्रे नमः ॐ मोक्षदायै नमः ॐ ब्रह्मभूदिन्यै नमः ॐ ब्रह्मविद्यायै नमः ॐ चिदानन्दाय नमः ॐ भवज्ञै नमः ॐ भयनाशिन्यै नमः ॐ ीदत्रयात्मकायै नमः ॐ अनन्ताय नमः ॐ तत्त्वातज्ञानमज्ञर्यै नमः ॐ व्याससङ्ग्रथितायै नमः ॐ पूताय नमः ॐ संसारमलमोचन्यै नमः ॐ सर्वशास्त्रमय्यै नमः ॐ मात्रे नमः ॐ सर्वतीदमय्यै नमः ॐ तत्त्वमस्यादिवाक्योस्तब्रह्मतत्त्वागगाहिन्यै नमः ॐ शान्तिप्रदायै नमः ॐ परानन्दाय नमः ॐ बोधमृततरङ्गिण्यै नमः ॐ विश्वसंस्कृतिसमुद्भूतायै नमः ॐ विश्वधर्मप्रचारिण्यै नमः ॐ विश्वैकरचनायै नमः ॐ रमणीयार्धभासिताय नमः ॐ रम्यायै नमः ॐ विश्वमानवसम्पूज्याय नमः ॐ विश्वमङ्गलकारिण्यै नमः ॐ विश्वसिद्धान्तसम्मान्यै नमः ॐ विश्वसम्मोहनासिन्यै नमः ॐ विश्वस्वरूपिण्यै नमः ॐ विश्ववन्द्यायै नमः ॐ विश्वतत्त्वाप्रकाशिन्यै नमः ॐ गुणातीततत्त्वादभासिन्यै नमः ॐ ग्रन्थिभेधिन्यै नमः लोकोत्तरगुणोपेताय नमः ॐ लोकोचितमतान्वितायै लोको नमः ॐ लोकोद्धरणसंशीलाय नमः ॐ लोकमोदाप्रवर्धितायै नमः ॐ विहिता किल नमः ॐ शुभोजः पदघुम्बितायै नमः ॐ अनिर्वाच्याय नमः ॐ गम्भीराय नमः ॐ नित्यायै नमः ॐ नित्यसुखप्रदायै नमः ॐ नैकव्याख्यानसम्भिन्नाय नमः ॐ नानाचार्यसमधृताय नमः ॐ स्वस्वानुकूलभावार्धशोभिताय नमः शान्तिदान्तिदायै नमः ॐ नित्यनूतनभावार्धदायिन्यै नमः ॐ लोककामदायै नमः ॐ प्राच्यापाश्चात्यकाम्डां तर्निवासीजनमोदिन्यै नमः ॐ अक्षरायै नमः ॐ अद्वेषिण्यै नमः सर्वकालधर्मप्रबोधिन्यै नमः ॐ दैवसम्पत्सु सम्पन्नायै नमः ॐ असुरभावादिवर्जितायै नमः ॐ अष्टादशमहायोगभूषितायै नमः ॐ भ्रष्टतारिण्यै नमः ॐ स्त्रीसूद्रसमुद्धर्तये नमः समभावविशोभिन्यै नमः ॐ ईच्छाप्रसूतजात्यादिदुरहङ्कारघातिन्यै नमः ॐ चण्डालाद्विजसूत्रादि सर्वोद्धरणतत्परायै नमः ॐ मायाविनोधिन्यै नमः ॐ सत्यायै नमः ॐ द्वन्द्वभेदविनाशिन्यै नमः अभेदभावपीयूषवर्षिन्यै नमः ॐ ज्ञानभासिन्यै नमः ॐ त्यागरूपायै नमः ॐ अनवध्याय नमः ॐ विमुक्तफलनासिन्यै नमः ॐ यताधिकारिनिष्कामकर्मध्यानादिबोधिन्यै नमः ॐ भवमग्नप्रजानौकायै नमः धच्चेदविचक्षणाय नमः ॐ भगवद्भावसम्पूर्णाय नमः ॐ भववारिधितारिण्ये नमः ॐ समाये नमः ॐ निष्कल्मायै नमः ॐ निर्मलायै नमः ॐ शान्ताय नमः ॐ सर्वतेजोमय्यै नमः ॐ शुभायै नमः ॐ तमोविमूढलोकान्धकारणोदनचन्द्रिकायै नमः ॐ श्रुत्यन्तगतत्वार्धभोधिन्यै नमः ॐ भोधभासुराय नमः ॐ भोधामृतपयश्लुक्लाय नमः ॐ पार्दवत्सतरान्विताय नमः ॐ दृकृष्णाय नमः ॐ गोरूपाय नमः ॐ कामधेनवे नमः ॐ सुगान्तिकाय नमः ॐ क्लिन्नपार्दतमोहन्त्रय नमः ॐ क्षात्रधर्मप्रवर्तिकाय नमः कर्तव्यचूदधीमूडा जनसत्पदर्शिकायै नमः ॐ सर्वसंन्याससंलक्ष्यायै नमः ॐ पूर्णाब्रह्मप्रबोधिन्यै नमः ॐ कलिसन्तस्तनसम्मूढलोकत्राणचणायै नमः ॐ परायै नमः इति श्रीगीताष्टोत्तरशतनामावलि सम्पूर्णम्